लघुसिद्धान्तकौमुदी अथ अच्सन्धिः। इको यणचि इकः स्थाने यण् स्यात् अचि संहितायां विषये सुधी उपास्य इति स्थिते तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम्। स्थाने अन्तरतमः प्रसंगे सति सदृशतम आदेशः स्यात् सुधीय उपास्य इति जाते। अनचि च अजः परस्य यरः द्वे वा स्तः न तु अचि इति धकारस्य द्वित्वेन सुधीय उपास्य इति जाते। झलां झष् झषि स्पष्टम् इति पूर्वधकारस्य धकारः। संयोगान्तस्य लोभः संयोगान्तं यत् पदं तदन्तस्य लोभः स्यात्। अलो अन्त्यस्य षष्ठी निर्दिष्टः अन्त्यस्य अलः आदेशः स्यात् इति यलोभे प्राप्ते यणः प्रतिषेधो वाच्यः इति वार्तिकः। सुद्युपास्यः मध्वरिः दात्रंशः लाकृतिः इति उदाहरणाः। एचो अयवायावः एचः क्रमाद् अय्य अव् आय् आव् इति एते स्युः अचि यथासंख्यमनुदेशः समानाम्। समसम्बन्धी विधिर् यथासंख्यं स्यात्। हरये विष्णवे नायकः पावकः इति उदाहरणाः। वान्तो इ प्रत्यये यकारादौ प्रत्यये परे ओदौतोः अव् आव् एतौ स्तः। गव्यं नाव्यम् अध्वपरिमाणे च गव्योदिः इति। अथेङ् गुणः अत् एङ् च गुणसंज्ञः स्यात्। तपरस्तत्कालस्य तः परो यस्मात् सः च तात्परश्च उच्चार्यमाणः समकालस्य एव संज्ञा स्यात्। आद्गुणः अवर्णादचि परे पूर्वपरयोरेको गुण आदेशः स्यात्। उदाहरणार्थम् उप इन्द्रः उपेन्द्रः गंगा उदकं गंगोदकम्। उपदेशे अजनुनासिकः इत् उपदेशे अनुनासिको अच् इत् संज्ञः स्यात्। प्रतिज्ञा अनुनासिक्याः पाणिनीयाः। लणुर् सूत्रस्थवर्णेन सह उच्चार्यमाणः रेफो र लयोः संज्ञा। उरण्ड्रपरः ऋ इति त्रिंशतः संज्ञे इति उक्तम्। तत्स्थाने यः अण् सा रपरः सन्नेव प्रवर्तते। कृष्णर्थी तवल्कारः इति उदाहरणार्थम्। लोभः शाकल्यस्य अवर्णपूर्णयोः पदान्तयोः यवयोः लोभो वा अशि परे पूर्वत्र सिद्धं सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धा। त्रिपाद्यामपि पूर्वं प्रति परं शास्त्रम् असिद्धम्। हर इह हर इह इति रूपौ। विष्ण इह विष्णविह इति। वृद्धिरादैच् आत् ऐच् च वृद्धिसंज्ञः स्यात्। वृद्धिरेचि आदेचि परे वृद्धिरेकादशः स्यात्। गुणापवादः कृष्ण एकत्वं कृष्णैकत्वम्
गङ्ग ओगः गङ्गौकः देव ऐश्वर्यं देवैश्वर्यं कृष्ण औत्कण्ठ्यं कृष्णौत्कण्ठ्यम् इति एत्येतत्यूत्सु अवर्णाद् एजाद्योः एत्येतद्योः ऊठि च परे वृद्धिरेकादशः एकादेशः स्यात् उभैति उभैतते प्रष्टौहः एचाद्योः किम् उपेतः मा भवान् प्रेति तत् अक्षादूहिन्याम् उपसङ्ख्यानाम् इति वार्तिकः अक्षौहिणी सेना प्रादुहोठोठ्येषैषेषु प्रौहः प्रौढः प्रौढिः प्रैषः प्रैष्यः हृदे च तृतीया समासे इति वार्तिकः सुखेन हृदः सुखार्थः तृतीयेति किं परमर्थः वत्सतर कम्बल वसनार्न दशनामृणे इति वार्तिकं प्रार्णं वत्सतरार्णम् इत्यादि उपसर्गाः क्रियायोगे प्रातयः क्रियायोगे उपसर्गसंज्ञाः स्युः प्रा परा अप सम् अनु अव निस् निर् दुस् दुर् वि आङ्नि अदि अपि अदि सु उत् अभि प्रति परि उप एते प्रातयः भूवादयो धातवः क्रियावाचिनो भादयो धातुसंज्ञाः स्युः उपसर्गाद् धृति धातौ अवर्णान्ताद् उपसर्गाद् ऋकारादौ धातौ परे वृद्धिरेकादेशः स्यात् प्रऋच्छति प्रार्च्छति इति एङि पररूपम् आदुपसर्गाद् एङादौ धातौ पररूपमेकादेशः स्यात् प्रएजते प्रेजते उप ओषति उपोषति इति उदाहरणार्थम् अचो अन्त्यादि टी अजां मध्ये यो अन्त्यः स आदिर्यस्य तट्टिसंज्ञं स्यात् शकन्ध्वादिषु पररूपं वाच्यम् इति वार्तिकः तत् च ठेः शकन्तुः कर्कन्तुः मनीषा आकृतिगणोऽयं मार्तण्डः इति ओमाङोश्च ओमि आङि चात्परे पररूपमेकादेशः स्यात् इति शिवाय ओम् इति शिवायोम् शिव एहि इति अन्तादिवश्च योऽयमेकादेशः स पूर्वस्य अन्तवत् परस्य आदिवत् इति शिव एहि शिवेहि इति अकः सवर्णे दीर्घः अकः सवर्णे अचिपरे पूर्वपरयोर्दीर्घ एकादेशः स्यात् दैत्य अरि दैत्यारिः श्री ईशः श्रीशः विष्णु उदयः विष्णूदयः होतृ ऋकारः होतृकारः इति उदाहरणार्थम् एङः पदान्तादति पदान्ताद् एङो अतिपरे पूर्वरूपमेकादेशः स्यात् हरे अव हरे वा विष्णो अव विष्णो वा इति उदाहरणार्थम् सर्वत्र विभाषा गोः लोके वेदे च एङन्तस्य गोः अदि वा प्रकृतिभावः पदान्ते गो अग्रम गोग्रम एङन्तस्य किं चित्रवग्रम पदान्ते किं गोः अनेकाल षित् सर्वस्य इति प्राप्ते ङिच्छ
ङित् अनेकाल्यभि अन्त्यस्य एव स्यात् अवङ् स्फोडायनस्य पदान्ते एङन्तस्य गोः अवङ् वा अचि गवाग्रं गोग्रं पदान्ते किं गवी इन्द्रे च गोरवं स्यादिन्द्रे गवेन्द्रः दूरात् दूधे च दूरात् सम्बोधने वाक्यस्य टेः प्लुतो वा प्लुतप्रग्रह्या अचि नित्यम् एते अचि प्रकृत्या स्युः आगच्छ कृष्ण अत्र गोश्चरति ईदूदे द्विवचनं प्रग्रह्यम् ईदूदेदन्तं द्विवचनं प्रगृह्यं स्यात् हरि एतौ विष्णु इमौ गङ्गे अमू इति अदसो मात् अस्मात् परौ ईदूदौ प्रगृह्यौ स्तः अमी ईशाः रामकृष्णावमू आसादे मात् किम् अमुकेऽत्र चादयो असत्त्वे अद्रव्यार्थाः चादयवः निपाताः स्युः प्रादयः एते अपि तथा निपात एकाचनाङ् एको अच् निपात आङ् वर्जः प्रगृह्यः स्यात् इ इन्द्रः उ उमेशः वाक्यस्मरणयोरङित् आ एवं नु मन्यसे आ एवं किल तद् अन्यत्र ङित् आ ईषदुष्णम् ओष्णम् ओत् ओदन्तो निपातः प्रगृह्यः स्यात् अहो ईशाः सम्बुद्धौ शाकल्यस्येतावनार्षे सम्बुद्धिनिमित्तक ओकारो वा प्रगृह्यः अवैदिके इदौ परे विष्णो इति विष्ण इति विष्णविति मय उञो वो वा मयः परस्य उञो वो वा अचि किम उक्तम् इत्यत्र किम् उक्तम् विकल्पेन किमु उक्तम् इत्यपि इको असवर्णे शाकल्यस्य ह्रस्वश्च पदान्ता इको ह्रस्व वा स्युः अवर्णे अचि असवर्णे अचि पदान्ता इको ह्रस्व वा स्युः अवर्णे असवर्णे अचि इति ह्रस्वविधि सामर्थ्यात् न स्वरसन्धिः चक्रि अत्र चक्र्यत्र इति द्वौ रूपौ पदान्ता इति किं गौर्यौ इति अचोरहाभ्यां द्वे अजः पराभ्यां रेफहकाराभ्यां परस्य यरो द्वे वा स्तः गौर्यौ न समासे इति वार्तिकः वाप्यश्वः इति उदाहरणार्थम् ऋत्यकः ऋति परे पदान्ता अकः प्राग्वद् वा ब्रह्म ऋषिः ब्रह्मर्षिः पदान्ताः किम् आर्चत् इति अच् सन्धिः समाप्तः हरि ओम् तत्सत्